श्रीगुरुभ्यो नमः हरिः ॐ सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावकै ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ अथ श्रीदेवी सूक्तम् ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवै अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनो भाग् अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुत भूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये ए ए यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनिवसूनां चिकितुषे प्रथमा यज्ञयानां तां मा देवा व्यदतु पुरुत्रा भूरिस्तात्रां भूर्या वेशयन्ते मया सोऽन्नमत्ययो विपश्यति यः प्राणिति य एं शृणोत्युक्तम् अमन्तभूमान्त उपक्षयन्ति श्रुतिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुदमानुषेभिः यं कामयेतन्तमुग्धं कृणोमि तं ब्रह्माणं तमृषिन्तं सुमेधाम् अहं रुद्राय धनुरतनोमि ब्रह्मद्विशेषरवेहं तवाउ अहं जनाय समदं कृणोम्यहं जावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन् मम योनिरप्स्व अन्तःसमुद्रे ततो विधिष्ठे भुवनानु विश्वोदामोन्द्यां वष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर येन पृथिव्यै तावति महिना सम्बभूव ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ तत्सत् श्रीकृष्णार्पणमस्तु श्रीरामकृष्णार्पणमस्तु। श्रीकालिकाचरणारविन्दार्पणमस्तु। इति श्रीदेवी सूक्तं समाप्तम्।